वीर्यार्जुनो नमः राज बाहु सहस्रवन तत्स स्मरण मात्रेन कथम नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राज बाहु सहस्रवन तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहुसहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ
कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण कथं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण कथं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण कथं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहू सहस्रवन् तत्स्मरण मात्रेण गतं नष्टं च लभ्यते।